अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। 870-संख्याकपुण्यतिथेः अवसरे देशेन महात्मगान्धिवर्यः सश्रद्धं स्मर्यमाणः। प्रधानमन्त्री नरेन्द्र मोदी प्रार्थनासभायाः अथ ततः पश्चात् हुतात्मदिवससमारोहे अपि कुर्यात् अद्य सहभागम्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य गच्छेत् असमराज्यं प्रति। राज्ये तत्र विधानसभायाः नूतनभवनस्य आधारशिलां संस्थापयेदसौ। दलीयपदाधिकारिभिः सह अपि अनुष्ठीयात् समुपवेशनं तत्र। राजधान्यां नवदिल्ल्याम् अद्य जायेत भारतस्य अरबवर्तिदेशानां च वरिष्ठाधिकारिणां विशिष्टम् उपवेशनम्। सहभागिताविस्तारविषये अत्र दीयेत अधिकावधानम्। भारत संयुक्तारबामीरातदेशौ च एतदर्थं कुरुतः सहाध्यक्षताम्। यूरोपीय संघः ईरानदेशस्य रिवोल्यूशनरी गार्ड इत्येतद् आतङ्कवादिसङ्घटनत्वेन घोषितवान्। प्रदर्शनकारिणां विरुद्धं रक्तपातपरं कार्यजातमालक्ष्य उद्घोषणमेतत्। अथ टेनिस् क्रीडायाः ऑस्ट्रेलियन ओपन इत्येतस्याः प्रतियोगितायाः पुरुषैकलवर्गीये उपान्त्यचक्रीयस्पर्धे अद्य जोकोविच सिनर इत्येतयोः अथ अल्कराज ज्वेरेव इत्येतयोः च मध्ये जायेत स्पर्धा। साम्प्रतं वार्ताः विस्तृतीकृताः। सकलः अपि देशः अद्य महात्मगान्धिवर्यस्य 870-संख्याकपुण्यतिथेः अवसरम् आचरन् अस्ति। तावत् 870-संख्याकपुण्यतिथेः अवसरे देशेन तत्र महात्मगान्धिवर्यः सश्रद्धं स्मर्यमाणः। प्रधानमन्त्री नरेन्द्र मोदी अपि तावत् प्रार्थनासभायाः अथ ततः पश्चात् हुतात्मदिवसस्य समारोहे विशिष्टं सहभागं स्वकं कुर्यात्। तावत् ह्यः देशस्य 770-संख्याकस्य गणतन्त्रदिवससमारोहस्य आधिकारिकं समापनं बीटिंग द रिट्रीट इत्याख्यायाः सैन्यसङ्गीतसङ्गोष्ठ्याः अनुष्ठानेन समम् अभवत्। अनुष्ठानस्य एतस्य आरम्भः राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः उपस्थित्या सममेव सञ्जातः। सैन्यत्रयस्य प्रमुखैः द्रौपदी मुर्मुवर्याम् आलक्ष्य ससत्कारं नमः अभ्यर्पितम्। ततः सैन्यबलस्य विविधैः दलैः समवेत सैन्यसङ्गीतसम्प्रस्तुतयः विहिताः। ध्यातव्यमस्ति यत् एतस्मिन् अनुष्ठानविशेषे उपराष्ट्रपतिः, प्रधानमन्त्री, रक्षामन्त्री, अन्ये च गणमान्याः अपि उपस्थिताः आसन्। अवधेयास्पदं यत् भव्यतया अनुष्ठितस्य बीटिंग द रिट्रीट इत्येतस्य हि समारोहस्य विषये प्रधानमन्त्रिणा नरेन्द्र मोदिना ह्यः एव एक्स इत्याख्य सामाजिकान्तर्जालपटले लिखितमासीत् यत् बीटिंग द रिट्रीट इत्याख्या सैन्यसङ्गीतसङ्गोष्ठी गणतन्त्रदिवसोत्सवस्य समापनमिति स्वीक्रियते। वस्तुतः देशस्य रक्षणाय समर्पितानां सशस्त्रं सैन्यबलं समग्रम् अभिलक्ष्य वयम् अत्यन्तं गर्विताः इति। वस्तुतः भारतीय सनातनपरम्परायां सर्वथा समादृतेषु ज्ञानस्य शाश्वतनिधिषु वेदेषु अपि सैन्यगतशौर्यस्य विजयोद्घोषवर्णनं लभ्यते। एतस्मिन् क्रमे प्रधानमन्त्री मोदी अपि अथर्ववेदस्य वचनविशेषं सुभाषितस्वरूपेण तत्र सम्प्रस्तुतवान्। केरलराज्यस्थितस्य प्रसिद्धस्य आर्यवैद्यशाला विशेषस्य शताब्दी समारोहम् अभिलक्ष्य प्रधानमन्त्री नरेन्द्र मोदी अचिरादेव शुभकामनाः प्रकटितवान्। आयुर्वेदस्य प्राचीनपरम्परायाः सुदृढीकरणाय सर्वतः शुद्धया वैज्ञानिक्या च रीत्या एतस्य विकासक्रमप्रवर्धनाय किं वा समाजस्य आरोग्यकल्याणादिदृष्ट्या योगाभ्यर्पणाय प्रधानमन्त्री मोदी आर्यवैद्यशालाम् एतां विशिष्य श्लाघितवान्। प्रधानमन्त्रिणा नरेन्द्र मोदिना आयुर्वेदस्य निरन्तरप्रवर्धनार्थं वैश्विकमान्यताख्यापनाय च केन्द्रप्रशासनस्य प्रतिबद्धता अपि
पुनः पुनः ख्यापिता। तेन उक्तं यत् अचिरादेव यूरोपीयसङ्घेन सह समाचरितः मुक्तवाणिज्यगतः सन्धिविशेषः नूनम् आयुर्वेदस्य वैश्विकप्रचारक्रमं किं वा तद्वेगं द्विगुणितं कुर्यात् इति। आयुर्वेद जैसी प्राचीन चिकित्सा पद्धति को प्रमोट करने के लिए सरकार हर बड़े मंच पर इसे गर्व से आगे रख रही है। आप सभी जानते हैं कि अभी यूरोपियन यूनियन के साथ ट्रेड एग्रीमेंट की ऐतिहासिक घोषणा हुई है। मुझे ये बताते हुए खुशी है कि ये ट्रेड एग्रीमेंट इंडियन ट्रेडिशनल मेडिसिन सर्विसेज और प्रैक्टिशनर्स को एक बड़ा बूस्ट देगा। ईयू मेंबर स्टेट्स में जहां रेगुलेशंस मौजूद नहीं हैं, वहां हमारे आयुष प्रैक्टिशनर्स भारत में हासिल की गई अपनी प्रोफेशनल क्वालिफिकेशन के आधार पर अपनी सर्विसेज प्रदान कर सकेंगे। इसका बहुत बड़ा लाभ आयुर्वेद और योग से जुड़े हमारे युवाओं को होगा। इस एग्रीमेंट से यूरोप में आयुष वेलनेस सेंटर्स की स्थापना में भी मदद मिलेगी। फेब्रुवरी मासस्य प्रथमे दिनाङ्के प्रस्तोष्यमाणात् अर्थसङ्कल्पात् पूर्वं केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या ह्यः लोकसभायां ततः राज्यसभायामपि वर्तमानवित्ताब्दस्य आर्थिकसर्वेक्षणं सम्प्रस्तुतवती। एतस्य आधिकारिकप्रपत्रस्य माध्यमेन गतवर्षसम्बद्धायाः भारतीय अर्थव्यवस्थायाः सर्वतः दिग्दर्शनं जातम्। आर्थिकसर्वेक्षणस्य आधारेण देशस्य सकलराष्ट्रियोत्पादवृद्धेः आगामि वित्तीयवर्षे प्रतिशतं पादोनसप्तमानतः प्रायः सपादसप्तमिता यावत् भविष्यति इति अनुमितमस्ति। अर्थसङ्कल्पपूर्वसमीक्षायाम् उक्तमस्ति यत् समग्रतया वैश्विकानिश्चिततायाः मध्ये वृद्धिदृष्टिकोणप्राबल्यमस्ति। एतदर्थम् अवधानतायाः आवश्यकता अस्ति, परन्तु नैराश्यवादिनाम् आवश्यकता कथमपि नास्ति इति। आर्थिकवृद्धिसम्बद्धानुमानक्रमे विगतवर्षेषु कार्यान्वितानां नीतिगतपरिष्काराणां प्रभावः विशिष्य विचारितः अस्ति। I rise to lay on the table a copy each of the following papers, Hindi and English versions: Economic Survey 25-26, Economic Survey 25-26 Statistical Appendix. केन्द्रीय गृहमन्त्री अमित शाह अद्य असमराज्यं प्रति गच्छेत्। तत्र राज्ये विधानसभायाः नूतनभवनस्य आधारशिलामपि असौ संस्थापयेत्। ततः पश्चात् असौ दलीयपदाधिकारिभिः सह अपि तत्र विशिष्टं समुपवेशनम् अनुष्ठीयात्। उच्चतमन्यायालयेन यूजीसी इत्येतस्य किं वा विश्वविद्यालयानुदानायोगस्य नूतनेषु परं बहुधा विवादपरेषु समानतास्थापकनियमेषु ह्यः अवरोधादेशः स्वीयः ख्यापितः। मुख्यन्यायाधीशस्य सूर्यकान्तस्य, न्यायमूर्तेः जॉयमाल्य बागची इत्येतस्य च पीठेन एतस्मिन् प्रकरणविशेषे वादश्रवणं विहितम्। वस्तुतः विश्वविद्यालयानुदानायोगेन अचिरादेव ख्यापितं गतानाम् एतेषां नूतनानां नियमानां विरुद्धम् अध्यर्थितासु अनेकयाचिकासु वादश्रवणं विदधता उच्चतमन्यायालयेन विश्वविद्यालयानुदानायोगः प्रत्युत्तरणाय आदिष्टः अस्ति। अथ एतद्विषयिण्याः उच्चस्तरीयसमित्याः सङ्घटनस्य अपि युगपदादेशः स्वीयः ख्यापितः। वादश्रवणकाले मुख्यन्यायाधीशः सबलम् अवदत् यत् विषयः एषः नूनं विभाजनकारी भवितुमर्हति, यदि याः परिणामाः भयङ्कराः च भवितुमर्हाः इति। तेन इतोपि उक्तं यत् उच्चतमन्यायालयः एव समीक्षैकलक्षान्वितायाः उच्चसमित्याः सदस्यानां नाम्नां विषये अन्तिमं निर्णयं करिष्यति इति। ध्यातव्यमस्ति यत् उच्चतमन्यायालयेन मार्च मासस्य 29 दिनाङ्कं यावत् विश्वविद्यालयानुदानायोगाय प्रत्युत्तरणाय कालावधिः प्रदत्तः अस्ति। न्यायालयेन सहैव स्पष्टीकृतं यत् विश्वविद्यालयानुदानायोगस्य एते नूतनाः समानतास्थापकाः नियमाः एतदवधिं यावत् कार्यान्विताः न भविष्यन्ति इति। जो हमारा लगातार आर्गुमेंट था सर्वोच्च न्यायालय के सामने के 3C, जिसके अंदर जातिगत भेदभाव की बात की गई थी, उसमें जनरल कास्ट को छोड़कर बाकी सभी कास्ट को उसमें इंक्लूड किया गया था। और कहीं ना कहीं ये दर्शाया जा रहा था कि जनरल कास्ट ही सिर्फ
जो है वो टारगेट करती है और कास्ट को, उसको लेकर बहुत चिंता व्यक्त की है। और कहीं ना कहीं जो डिवाइड करने की बात, समानता की हमारा संविधान बात करता है, लेकिन ये रूल रेगुलेशन जो है वो कहीं ना कहीं विद्यार्थियों को डिवाइड करने का जो मामला है उसमें सामने आ रहा है। और ये सीजीआई ने बिल्कुल साफ साफ माना कि रूल रेगुलेशन में कमी है और इसको सोचना और देखना पड़ेगा। इसी को लेकर उन्होंने कहा, एक सजेशन भी आया है कि एक कमेटी गठित की जाए और उस कमेटी के अंदर लीगल एमनी है, जो लोग एकेडमिक्स के हैं, कानूनी जानकार हैं, उन सबको रखा जाए और दोबारा से इसके बारे में फ्रेम करने के बारे में सोचा जाए। साथ साथ इसको स्टे कर दिया गया है। राजधान्यां नवदिल्ल्याम् अद्य भारतस्य अरबवर्तिदेशानां च वरिष्ठाधिकारिणां मध्ये विशिष्टम् उपवेशनं जायेत। सहभागिताविस्तारविषये तावत् अत्र अधिकम् अवधानं दीयेत। भारत संयुक्तारबामीरात देशौ वस्तुतः एतदर्थं सहाध्यक्षतां कुरुतः इत्यपि अवधानयोग्यं तथ्यम्। दिवसेषु एतेषु मानसिकं स्वास्थ्यं सर्वेभ्यः आयुर्वर्गीयेभ्यः तत्रापि विशिष्य युवजनेभ्यः गम्भीरचिन्ताविषयत्वेन स्वीक्रियमाणम् इति नास्ति कस्मैचित् विज्ञाय तत्र प्रच्छन्नं तथ्यम्। एतदेव तथ्यम् अवलम्ब्य योगदास सत्संग सोसाइटी ऑफ इंडिया इत्याख्यस्य संस्थाविशेषस्य स्वामी आद्यानन्दगिरेः कृष्णयोगमाध्यमेन अवसादचिन्ते दूरीकृत्य सफलता प्राप्तिः इत्येतस्य हि विशेषसत्रस्य अनतिचिरमेव आयोजनं विहितवान्। दैनन्दिनजीवने अवसादस्य चिन्तायाश्च प्रभावपूर्णं न्यूनीकरणं यथा स्यात् तदर्थं व्यावहारिकयुक्तिविषये जागरूकतासंवर्धनं वस्तुतः एतस्मिन् आयोजने छात्रैः एव विहितम्। तावत् आयोजनसम्बद्धे सत्रविशेषे स्वामी आद्यानन्दगिरिः कृष्णयोगमाध्यमेन मानसिकशान्तिसम्प्राप्त्यर्थम् अभीप्सितान् उपायान् प्रकाशितवान्, तथा च उपस्थितैः छात्रैः विहितानां प्रश्नानाम् उत्तराणि अपि प्रदत्तवान्। गणतन्त्रदिवसस्य पूर्वसन्ध्यावसरे पद्मपुरस्काराः समुद्घोषिताः आसन्। भवन्तः जानन्ति एव यत् एतस्मिन् क्रमे आहत्य 31,100 श्रेष्ठजनाः पद्मपुरस्कारार्थं चिताः सन्ति इति। यत्र 5 जनाः पद्मविभूषणसम्मानेन, 13 जनाः पद्मभूषणसम्मानेन अथ 13,100 जनाः च पद्मश्रीसम्मानेन अलङ्कृताः भविष्यन्ति इति ध्यातव्यतथ्यम्। वस्तुतः अत्र पद्मभूषणसम्माननार्थं प्रसिद्धः संस्कृतविद्वान् शतावधानी रा गणेशवर्यः अपि चितः अस्ति इति संस्कृतजगते नूनं गौरवाय। ईदृशः पुरस्कारः पूर्वमेव महद्भ्यः प्राप्तः, यथा भारतरत्नप्रशस्तिः पी.वी. काणेवर्यस्य अलङ्कारः अभूत्, तथैव पद्मविभूषणप्रशस्तिः नैकेषां विदुषां सभाजनम् अभूत्, यथा वर्तन्ते महान्तः विद्वांसः रामभद्राचार्यादयः। तथैव पद्मभूषणपुरस्कारेण पुरस्कृताश्च डॉक्टर वी. राघवन महोदयः, बलदेव उपाध्यायवर्यः एवं नैके सन्ति आसनश्च विद्वांसः। सम्प्रति मद्भागधेयं यत् तत् प्राप्तम्, अतः अहं सर्वेषां पक्षतः, संस्कृत विद्वत्पक्षतः, संस्कृतकविपक्षतः पुरस्कारमिमं सम्प्राप्य भारतमातुः चरणतले समर्पयामि। वस्तुतः प्रत्युत्पन्नः शतावधानी विशिष्टः च कविः रा गणेशवर्यः अवधानकलायाः विविधासु भारतीयभाषासु व्यापकताविषये अपि स्वीयान् प्रेरकविचारान् समुपस्थापितवान्। अवधानकलायाः पुरस्काररूपेण प्राप्तम् इमां प्रशस्तिं तावत् अवधानकलायाः गौरवमित्येव मन्ये, यतोहि एषा कला न तावत् प्रचुरा अवतरहेषु, अतः अनया प्रशस्त्या अवधानकला प्रत्युज्जीविता अखिले भारते देशे व्याप्ता च स्यादिति मम आशा। तथैव कर्णाटकभाषया तथा संस्कृतभाषया च विद्यमाना एषा कला आन्ध्रभाषायामपि प्रचुरा एवं दाक्षिणात्यकलासु अन्यतमेति जाता एषा कला। अनेन पुरस्कारेण एषा कला अखिलभारतव्याप्ता च भूयादिति आशासे। टेनिस् क्रीडायाः ऑस्ट्रेलियन ओपन इत्येतस्याः प्रतियोगितायाः पुरुषैकलवर्गीये उपान्त्यचक्रीयस्पर्धे अद्य तावत् जायेताम्। जोकोविच सिनर इत्येतयोः अथ अल्कराज ज्वेरेव इत्येतयोः च मध्ये स्पर्धा जायेत इति क्रीडाप्रेमिणां कृते अवधातव्यतथ्यम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।